नेत्रियं वानते शाम समूह अनैकांतिकत्वा सुषुप्तेकसिद्धः तदेको वशिष्ठः शिवः केवलोऽहम्।
ध्यासहानात् तदेको वशिष्ठः शिवः केवलोऽहम्।
माता पिता वान देवान लोका न वेदान यज्ञान तीर्थं ब्रुवन्ति सुषुप्तौ निरस्ताति शून्यात्मकत्वा तदेको वशिष्ठ शिव केवलोऽहम्
शैवं न तत्पाञ्चरात्रं न जैनं न मीमांसकादेवतं वा विशिष्टानुभूत्या विशुद्धात्मकत्वात् तदेको वशिष्ठ शिवः केवलोऽहम्। Thank you.
शास्त्रं न शिष्यो न शिक्षा न च त्वं न चाहं न चायं प्रपञ्चः स्वरूपावबोधो विकल्पासहिष्णुः तदेको वशिष्ठः शिव केवलोऽहम्
चूर्ध्वं न चाधो न चांतर न बाह्यं न मध्यं न तीर्यं न पूर्वापराधिक व्यापकत्वाद् खण्डैकरूप तदेको वशिष्ठ शिव केवलोऽहम् अरूपम्